प्राज्ञङ्ग्रवीडो इदकनकरजा बिन्दरानन्दिताजः जन्मादो यादमादिहं प्रतियतिवरहां प्रापकाणां गुणाणां मग्र्याणां परपकाणां तिरामुदितेदानन्दसन्दोहदानां ये तेषामेडदोषः प्रमटितमनदां दोषणां दोषकाणां दैत्यानामार्तिवन्दे समर्षवृतां दन्तवेनाद्युक्तः अच्चाविष्कर्दुकामं गलिमलकलजे पिञ्जने ज्ञानमार्गं वन्यं गन्धेन रुद्रां जमणिपणिवयो नायकाच्चैदिगद्य मध्वागं मन्त्रिसिद्धं गृमतगतवधो मानदश्यावतारं पातारं पारमिष्टं वसनपयपदां प्राप्तुरा पुण्यपुंसाम् उच्चद्वित्यप्रचण्डां विदुनदिकलोक्याप्तलोकावकाश विप्रब्धीमो विजय विविधजनकरां भागदड्डप्रकाण्डे वीरोदार्घ्यां गदाग्रां मयमयरमतं वागिदे भूविदद्यात् दद्यात्मज्ञानेतां यदि बलमितो भूमिपुंजामनिर्मे तं दारोदापनित्य पदमदन्ते तामपूरान् प्रोद्यद्विज्ञानवद्यः द्विति मणिकरणोद्रेण सम्पूरिनाथः त्रिवत्तां गादिमादो चिततरदरळ त्रिमदानन्दतीर्थः श्रीराम्भोतिर्विन्द्यात् भवद्धनभिमतं पूर्वे भूतिहेतुः मूर्धन्ये जोञ्जनर्मे दृढतरमगदे पच्यते वन्दवाजः क्षेत्रे रात्रे जुगानां भजति भूभि भविष्यद्रात्रे जुवत्रे अत्यन्तं दन्तदन्तं परितपदविगेहं दन्तापवाजः अस्माकं भक्तिमेकां भगवत उदते माधवश्चादवायो ताभ्रोष्णां वीरजुभ्रः प्रमाभगिनभो भोरिभो वृत्यभोते राजक्तरभोरिभोणां प्रमति मपिभो वीरिवभ्रे बभूवे येन ब्रोयब्रमस्ते प्रमदिजवटुम्बप्रवद्धुरपदास्यान् ब्रह्मजरवेदाववाचः श्रुति भय मपिभो भोक्षितो मायुक्षुन् एवं भावं भजन्ते सुरमकर्तनारारदं देदतेयं बाजुं देवासुरस्त्रे सहदाचलते चामरच्चारवेजः वैकुण्ठे कण्डलद्दस्तरहचलत्कान्तिकारुण्यलीलः लावण्यपूर्णकान्तं कुजाबालाग्नुलभागेडदम्बोरचान्द्रः आनन्दमन्दमन्दः ददयवरदा कुन्दमन्दारनन्द्या वक्ताम्बो दानदानः मुरपदमृदो गीतकैसुन्दरीणां वृन्दैरावन्दमुक्ते दुर्गमगोमदनागेन्द्रदेवेन्द्रदेवे मोकुन्दे मन्दिरेशिन् रविरतमधिगन्मोदिनां देवदेवः उत्तप्तादित्पणत्तिप्रकटकटकटत्मानसङ्कट्टनुद्या विद्युच्चूडत्पुलिङ्गं प्रकरविकरणक्वादिदेत्नादिदाङ्गान् उद्गाढं राजमानः क्रमतिगतगतकिङ्गले पङ्गिरेते प्रञ्जिरग्राणां गरेणां लपयति उपज्योषणो वित्पदाद्यः अस्मिन्नस्मद्गुरूणां हरिचरणनिरध्यानसन्मङ्गलानां विस्माकं राजभूमिं दुतारणिका दुर्गदेव्या प्रपन्नः यस्तोदां सीतास्ते दिवो बदलवक्ले शरीरमोकमत्त प्राय नन्दं गजन्त्यं नवे सतसदा पञ्चकष्टेरिकष्टे चुक्षामां रुक्तिरुक्षो रकरकराचिन्नविक्लो विदाख्यां नाम ज्ञानन्दगोवे चुरामुखमकरे पक्षेभिर्विक्तिनाकान् ऊयाकृन्मोदविक्कः किमुकुलकलिले तक्षणा जप्स्यजप्स्या यस्तो दादानिदं तत् सज्जित उपजिगते वज्रकल्पादलोकः मातरमे मातरिष्मं विदलदलगुरो प्रादिरिष्टः प्रबन्धो स्वामिन्दलपान्तरात्मन् रतरत्तहृदं जन्ममुक्त्यामयानां गोविन्दे देहभक्त्यं भवति भगवन्नोदितां रमनित्यां निराजां नित्यां तद्गुणाग्रणप्रतिं जातिदेमाश्वदेव विष्णोरत्तित्तमत्मां दिगिलगुणगणे तत्रपत्तिं गरिष्ठां तं चिट्टे चीदरभ्यां मम मुतपरिवारात्मना जैवगेदो यत्सन्दत्ते परिञ्जं तदनेकपारं दुर्भेन्द्रपूर्वे स्वाध्यायं तारतम्य चुटमपरितवाचिरत्मद्गुरुत्वं तत्त्वज्ञा मुक्तिमाजः सुखैजिगुरो योगदा तारतम्य दादक्षेमिष्टपद्यं तृतीये वणिनिगमो गोचरानित्यबद्धान् तामिष्टां दादिकाके तमति
सुबलं दुःखगच्छन्यदाज्ञः विष्णोराज्ञाविरिक्तं हृदये कथमधिया जातुजागरणयामः वन्देऽहं तन्मनोमः इतिमगितमः पौरुषो पौरुषारे यादस्ते गोवतारः सहित यभो ब्रह्मचर्यादिधर्मैः तस्नेहानं दहस्वरगरगरगितं विग्रहं देववाच मम मोहभवयः गुडायतमैदं भक्तिमध्याभिरामे प्रापञ्चां तत्र त्रयवहितममिदं योजने परमदन्तं यावत् सञ्जीवनाद्यो सदा निधिमधिकप्राणलङ्कामनिजे अद्राक्षे त्वत्पदं तं ततवदगिरिमत्माडगन्धं गिरित्वा यागं दे राघवाङ्ग्रो प्रणतमभिडते कक्षणे त्वामि लोकः क्षिप्तपश्चातिलेलं धृतमतरमते योजनानां च उच्च तावच्चित्कारवं या व्यापुललमगिवा भद्रविज्ञानुयात् तस्वस्थानत्तिकाकेः सरगदरशिलाज्वालितं जेतुनुष्ट चेदाङ्गं प्राविवाभूत कपिरमौलादीनमक्कोजनाय दुष्टारिपूरः स्फुटितकनक धर्म दुष्टादिकूटं निष्पीडं नाटकाद्रिं प्रकटकटकटाद्वादितं कोजनो भोयेनाजौ रावणालिः पिगनपटपटुरपट्टरिष्टं प्रतिष्ठं किन्निष्टे मेढदिष्टः प्रजाकरिघोडिब्राह्मृष्टकाष्ठः देवादेशप्रणेद्रे द्रिवणानपरापज्यरक्षोभिघात जाजेवो यद्रियातः सः भुजमकरो रामदामां कुन्दः दृष्ट्वा मे बालमिष्टे करतमुदरं मुनिर्यन्नस्य धन्यं तन्मं जगत्ता स्वगमदभक्तुमानन्दतीर्थः श्रीमन् नामं च वर्ता तमवेहो पारभद्रं प्रपद्ये द्वेगं त्यं वृद्धहं महारथनैवनाद्रामयन्तेन विद्रामजद्यो रजनपडमदा वाडविद्यासमुद्रः वाग्देवेदातविद्यः द्रविणदविदां द्रौपदे रुद्रवत्नः रज्जद्दारागभद्रः जैः हृदयदा पूर्णवेमाग्नियते याभ्यां दुश्चोचराजे गुरुकुलजनने तत्र विप्रोविदाभ्यां ब्रह्माभ्यां प्रोविदाभ्यां कृष्णनामस्तदाभ्यां निर्वेदाभ्यां जेज दिवचनमधियाभ्यानुवाभ्यामुवाभ्यां तुभ्यं चक्षेमशिभ्यः सनहितलोचनेभ्यो नमस्तु गच्छन्दो गन्धिगाजं परिदहनमदा पञ्चमत्यश्च भीमः दत्तं नाचकर्तं तमो मूरुवभिजाबीजगामाजदेदे पूर्णज्ञां नोजनोजां गुरुतोपजात्रिमदानन्दतीर्थः क्रीडामानन्दतीर्थं समरितकुदिया मोहगड्वेदवाजां वक्वे कोडीरडीगः कुटिलकटिमदेनु गोपगोमः दाक्षत्तं सत्कृत्वात् शरणकटिगा निम्मनादे तपदोदरे मायगोमायवस्ते दुरजनमदनां नित्य दाहं गदानुः प्रादिगन्धिं चिकितदेवता चावरज्योर्जञ्जुं व्याख्यामुद्दाकदुःखां भूर्वि मालब्धिलेखं संसारज्ञो निमग्नां चरणमचरणो भिक्षुतो भिक्षुदन्दर् भिक्ष्मा विप्रातितस्तन् जलनिधिशगणः सत्यवत्सा मौर्षेः वक्षच्चिन्नार्धवर्त्यं प्रकल भगवतो प्राकृतो ज्ञातदेहः हस्तो वत्तं समस्तः तुतिगतमदमे रत्नपूरं वदन्दैः हस्तं भूतोक्तगुप्ते गुणगणनिर्यातोदिया मातकृष्णं योजो व्यासाभिधानः
तमहरमरियं दक्षि तत्तप्रसाद सद्योगिद्योपलब्धे गुरुतमं गुरुं देवदेवं नमामि आज्ञावन्नेरदार्यं तिरजिबलिजरा लक्ष्मीकोटीरकोटो कृष्णस्य कृष्णकर्म ददनदरण दत्तिदो देवसङ्गैः भूमागत्य भूमं सुगमपुरो ब्रह्म पुत्रस्य भाषं दुर्भाषं यश्च दस्यो मणिमदौरितं वेडदृष्टवित्तं भूत्माके तेन दुग्धे जगणैरेणोपीठो विधाने तत्नाभि ब्रह्मचारी त्रिभुवनमजिते मध्यजिहके राजवराराध्यरभ्यहं पुनर्विपतिरिं प्रात कृष्णं तस्मात् कृत्वा भाषाय सम्यक् निजनुज भगवान् भारतात्तप्रकाशं वन्दे तं ताम्रपूर्णः प्रमदे मडिजना सेवितं देवन्दैः वन्दे वन्दारमेश प्रिया उदनगतं श्रीमदानन्दतीर्थं वन्दे मन्दाकिनीशरति मणिजला तेन सादित्यसङ्गं वन्देहं देहभक्त्या भवभगतगणं सज्जनामोदयन्तं सुब्रह्मण्याकदूरे दृगर्भृकेजवान्दतीर्थः श्रीमत्पात्तभ्यभक्तः कृतमकुतहरवायुदेवश्चदस्यः तस्मादादरेण गणितफलसंपादय एतयाय सम्प्राज्ञ मोदमन्दे प्रेतमधिगुणा मुक्तिमेते भजन्ति पां तस्मान् पुरभूतवैरबलवन्नादिङ्गमादश्चिडाः कुम्भोच्चाद्रीपाटनादिकपडो प्रत्येकभद्राकिताः श्रीमत्कण्ठीरवाजः प्रदर्शनकलां धारिताराकिदूर प्रत्यस्तद्वादशान्त परिपीठसंसामाविधानागृन्दैः लक्ष्मीकान्त समन्ततो विकलगन्धे वेदुत्तेजमं पश्यानुत्तम वस्तुधूरदरदोपास्तं कृतो तमः यद्रोश्वत्प्रदक्षिणे त्रिगुणप्रान्तोषिताग्निस्फुरद कज्जोत कमलिस्फुलिङ्गवरिदा ब्रह्मेशत्कोत्कराः हरि ओं त्रिविक्रम पंडिताधारद वासुति संपूर्णं श्रीकृष्णार्पणमस्तु यस्ते मन्नो वेदत्तत्सृगायकसागोज पुष्टते विश्वामान्धिका आत्यामदा समाजं सगाः द्विजासहस्रतेन दासादातः हरि ओं त्रिकोणबोधगुरुतीर्थपरिद्धिपारः कामारिमाजपजमाक्षरप्रसन्दिके पूर्वोत्तरामतरङ्गजरभ्युहुन्दः देवालिदेविदपरङ्गरिपयोजलग्नः देवीदवेदगुणपूर्जगत्सत्त्वान् यतोच्चभावङ्कनकृगणे समेतः दुर्वादिजापतिगिरिरुराघवेन्द्रः वाग्देवतां कृतं विमले करोतु सकलप्रदातः स्वपादगञ्जत्वेवक्तिमद्भ्यः कादसं वेददृष्टिभद्रः समासुरेन्द्रो वतमां सदायं ईराघवेन्द्रो हरिपादगञ्ज भवदुःखतूलः सन्दाक्षितिर्यसुगतिर्जाले समस्तरत्नग्रहेतुः धृत्तयोपप्रवदन्दतेतुः निरत्तदोषो निरभद्रवेदः प्रत्यक्तिमूतत्व दानवाजः विद्यप्रहिते महाविशेषो वैर्विरुपवदेशः सन्तानसन्तत्परिशुद्धभक्तिः विज्ञानवादेषु माडवादिः तत्त्वा शरीर समस्तदोषः तत्त्वासुरोर्यार्गुरुराघवेन्द्रः यत्त्वादोदकसन्धिगच्छुनुदे मुख्यापसादारिदः संख्यानुत्तम पुण्यसङ्गबृहत् प्रख्यातपुण्यावः दृष्टाबद्धगणाशमोभयमः विन्द्यानुसत्तप्रदो बन्धस्पन्द्रतमध्यतो क्रमः पापापः संशये यत्पादरिदाधिरिपूजिताङ्गां यत्पादपद्ममधुभागतमानसाये यत्पादितं किरणकिरणवादः तद्दिरदनं दुरदगाम्भूतं सरपदन्त्रो सन्त्रोषो श्रीमत्त्वमदवर्धनः विजन्दरकराभ्योतः वृन्दवरपुत्रकः श्रीराघवेन्द्रो चिराट् गुरुर्निष्ठाद्भुजापः ज्ञानभक्ति तृप्तायो यशस्त्री पुण्यवर्धनः पदेवाजयस्मादः वीरदिन्नादरो गुरुः सर्वविज्ञाप्रवीण्यन्यो राघवेन्द्रान् विद्यते अवल्पदीक्षित्याशवकेशवावजः अविष्टप्रार्थानिहो राघवेन्द्रान् विद्यते दयादाक्षिणवैराग्यः वाक्माणवगान्वितः शापानुग्रहशक्त्योन्नो राघवेन्द्रान् विद्यते अज्ञानकुप्रान्तिः संशया मृत्या ओं श्री राघवेन्द्राय नमः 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 ओं श्री राघवेन्द्राय नमः
ओम श्री राघवेंद्राय मष्टिष्टारदमंत्रिद दिविदा द्वारदादित्यं इष्टार्थकिन्नसंशया तरय प्राबलायप्ते निदा तत्रत्रक्षं शरणन्दस्य भृङ्गावलकञ्जलं तरसाधार्यान्त्य तरतीर्थप्राप्ते संवेद शास्त्रादिज्ञानसिद्धये संसारे शेषागरे परिवितो दादेदानुष्टरे सर्वादभ्रमर्भ्रमे कामादिभङ्गाकुले ज्ञानादिभ्रमदुभ्रमे मजे सुमादिवेनुग्रे दुष्टोषेषमुद्गुरो मामुद्गिरुपं तां राघवेन्द्रस्तोत्रं भक्तिपूर्वकम् अष्टकुष्ठार्लोकाणां पर्याभवेत् जीविधिष्ठिष्ट्या वीरमुपोऽपि वापदि पूर्णाहि पुनःसम्पत्ति स्तोत्रत्यादिभावेत् यज्जलजलमेधेन स्तोत्रे वारिमन्त्रं प्रत्यगदादोषः सर्वे जन्त्रज्ञात् यद्वृन्दावन आसाद्य कञ्जो विवादन स्तोत्रे यः कुर्यात् प्रदक्षिणे नमस्तुते तदङ्गालोदे देव गुरुराजप्राज्ञा सोमशोभराजस्य पुष्पासमागमे योऽहं स्तोत्रं जपं जपेत् उत्तमस्मेकावं द्रिपदेपादपङ्कजं जाम्बोदरं दादाडं जिन्दमे दतो रूपं पयामि देवतामण्डल खण्डमण्डलं पुष्टि सविग्रसुनिष्ठेवनोच्यत विशिष्टाम्बुजारि जनदे पोष्टान्तराविधविशिष्टार्थमोघपद मिष्टेडे तत्त्वं मम प्रेतार्थसूनुमनुचेष्टार्थमत्मविदविष्टोरुकान्तसमगे इष्टार्थसिंहदुतकाष्टाम्बुवाहनव राष्टाफलप्रभतनो कण्डीव वद्बबुल जिण्डीव जुम्बनरुचण्डी कुतोदिमः काण्डातिचित्रगतिचुण्डात्महै वरद बान्धात्ममेयचेताम् चण्डात्मचुण्डमद चण्डामधुर्यदय कण्डामि कण्डकरदो चण्डामहैजहय चुण्डाधृदेरुजमु कण्डाबलं प्रदिशमे दुर्वादिराहुमुख दुर्वादिदानवधुमर्मादिवेदनपटो धर्मात्मकान्तिवर निर्वात्मबान्धुवर दुर्माणदूतनिकुते जन्मन्तरिङ्गरुरि धन्वन्तरे हितरु धन्वद्वरीव वसुधान् कण्डे भवद्बबुल झण्डे वजुम्बनजु झण्डे गोदोदिमः काण्डति चित्रगति चुण्डात्महै वरद भाण्डात्ममेघचरिता चण्डात्मचुण्डमद चण्डामधुर्यदय कण्डामि कण्डकरदो चण्डामहैजहय चुण्डाधृदेरुजमु कण्डाबलं प्रदिशमे कान्ताय कल्याणगुणे कदाम्ने रवर्जुनाद प्रतिमप्रभाय नारायणाय अखिलकारणाय श्रीप्राणनाथाय
देशं दयानिधिं अज्ञानदेशं विद्युं स्वागं ज्ञानदेशं निगलक्यविख्यातं जगन्नाथपुरं वदेत् यज्ञेनायकवान् वदेत् पूर्वेः आध्यासन्ति देवाः मगापुन्द्रे मदे स्वाहा महादेवः गतिमहे तन्नो नागप्रचोदयात् श्रीवत्समाय समारोह